सहस्रवर्षेभ्यः पूर्वं यदा रेलयानं विमानं वा नासीत् तदा एकः युवकः सम्पूर्णां भारतभूमिं पद्भ्यां भ्रमितवान्। सः केरलतः हिमालयपर्यन्तं गतः। सः केवलं विद्वान् नासीत्, अपितु सः महान् दार्शनिकः। सः एव आदिशङ्कराचार्यः। आदिशङ्कराचार्यः अद्वैतवेदान्तस्य प्रवर्तकः। तेन नैके ग्रन्थाः, स्तोत्राणि, काव्यानि च रचितानि। सः 8म्यां शताब्द्याम् अभवत् इति मन्यते। वैशाखशुक्लपञ्चमी शङ्कराचार्यजयन्तिः इति सम्पद्यते। शङ्कराचार्यस्य जन्म केरलराज्ये कालडिग्रामे अभवत्। तस्य पिता शिवगुरुः, माता च आर्याम्बा। सः बाल्यादेव अतीव बुद्धिमान् आसीत्। 8 वर्षीयः बालशङ्करः चतुरः वेदान् अधीतवान्। सः संसारं त्यक्त्वा सन्न्यासं स्वीकर्तुम् इच्छति स्म, किन्तु तस्य माता तस्मै अनुज्ञां न दत्तवती। एकदा बालशङ्करः स्नानार्थं पूर्णानदीं गतः। विधिवशात् केनचित् मकरेण तस्य पादः गृहीतः। तदा सः स्वजननीं सन्न्यासार्थम् अनुज्ञां याचितवान्। अन्ते जनन्या अपि अनुमतिः दत्ता। किन्तु अहो आश्चर्यम्, तत्क्षणे एव शङ्करस्य पादः मुक्तः। ततः परं सः संसारं त्यक्त्वा सन्न्यासी अभवत्। नर्मदातीरे सः स्वस्य गुरुं गोविन्दभगवत्पादम् अमिलत्। तस्मात् वेदान्तस्य तत्त्वानि अधीतवान्। तदनन्तरं सः सम्पूर्णां भारतभूमिं भ्रमितवान्। मण्डनमिश्रसदृशपण्डितैः सह शास्त्रार्थं कृत्वा अद्वैतमतस्य प्रचारमकरोत्। एतस्य कृते द्वारका, पुरी, शृङ्गेरी तथा च बदरीनाथः एतेषु भारतस्य चतुर्दिक्षु तेन 4 मठानां स्थापना कृता। शङ्कराचार्येण नैके ग्रन्थाः रचिताः। सः उपनिषदां, गीतायाः, ब्रह्मसूत्राणां च भाष्यं लिखितवान्। किन्तु तस्य दार्शनिकपाण्डित्यं केवलं शास्त्रेषु सीमितं नासीत्। सामान्यजनानां कृते तेन नैकानि मधुराणि स्तोत्राणि अपि रचितानि। आदिशङ्कराचार्यः वेदान्तप्रवर्तकः, दार्शनिकः, महाविद्वान् तथा च प्रतिभावान् कविः अपि आसीत्। शङ्कराचार्यः केवलं 32 वर्षाणि जीवितवान्, किन्तु तावति स्वल्पकाले तस्य कार्यम् अद्वितीयमेव। 8 वर्षे चतुर्वेदी, 12 सर्वशास्त्रवित्, 16 कृतवान् भाष्यं, 32 मुनिरभ्यगात्।